सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्परां। नमः सर्वेभ्यः संस्कृतानुरागिभ्यः। मित्राणि भवतां सर्वेषां हार्दं हार्दं स्वागतं व्याहृत्य अहम् अद्य भवतां पुरस्तात् साङ्ख्यदर्शनमादाय कांश्चन प्रश्नान् प्रस्तौमि। साङ्ख्यदर्शनं विविधासु परीक्षासु अन्तर्भवति। वस्तुतः आभारतं यत्र कुत्रापि या कापि संस्कृतविषयिणी परीक्षा वर्तते, प्रायशः विविधासु परीक्षासु साङ्ख्यदर्शनम् आदाय प्रश्नाः समायान्ति। अतः अयं प्रयासः सर्वेषां परीक्षार्थिनां कृते उपयोगाय कल्पते। विशेषतः एसएसबी पीजीटी परीक्षायाः पाठ्यक्रमे अपि दर्शनस्य अंशः वर्तते। तर्हि एकैकं दर्शनमादाय वयं प्रश्नान् आलोचयामः। अत्र विशिष्टाः प्रश्नाः परीक्षादृष्ट्या एव वर्तन्ते। तर्हि सर्वेपि ससावधानम् अवलोकयन्तु। आरभामहे। तर्हि सर्वेपि प्रश्नाः परीक्षायै उपयोगिनः वर्तन्ते। तर्हि तत्र प्रथमः प्रश्नः वर्तते, साङ्ख्यदर्शनस्य प्रणेता कः? पश्यतु, अत्र साङ्ख्यदर्शनस्य प्रणेतुः नाम पृष्टं वर्तते। तर्हि साङ्ख्यदर्शनस्य प्रणेता कः इत्यत्र कणादः, कपिलः, जैमिनिः, पतञ्जलिः। तर्हि एतस्य सम्यक् उत्तरं भवति कपिलः। अत्र एवमपि प्रश्नः भवितुमर्हति यत् साङ्ख्यदर्शनस्य यः प्रणेता वर्तते कपिलः, कपिलस्य शिष्यः कः? तर्हि कपिलस्य शिष्यः वर्तते आसुरी। एवम् अस्माभिः ज्ञातव्यम्। आदौ कपिलः, तदनु आसुरी। भवन्तः लिखन्तु। तदनन्तरं पञ्चशिखः, पञ्चशिखतः अग्रे आगच्छति ईश्वरकृष्णः, यः साङ्ख्यकारिकायाः रचयिता। तर्हि ईश्वरकृष्णस्य गुरुः कः? पञ्चशिख। पञ्चशिखस्य गुरु आसुरी। आसुरेः गुरु कपिलः। तर्हि कपिलः भवति साङ्ख्यदर्शनस्य प्रणेता। तर्हि एतस्य सम्यक् उत्तरं कपिलः। तदनु प्रश्नः अस्ति, न प्रकृतिर्न विकृतिः कः भवति? तर्हि वयं जानीमः साङ्ख्यदर्शने तत्र यानि तत्त्वानि भवन्ति तेषां तत्र विभागः कृतः वर्तते। तर्हि तेषु तत्त्वेषु न प्रकृति न विकृति, कस्यापि प्रकृतिः नास्ति, कस्यापि विकृतिः अपि न वर्तते। तादृशं तत्त्वं किमस्ति? तर्हि न प्रकृतिर्न विकृतिः भवति पुरुषः। तदनु प्रश्नः वर्तते, साङ्ख्यदर्शनस्य प्रमाणेषु न गण्यते। तर्हि तत्र साङ्ख्यदर्शने कति प्रमाणानि भवन्ति? आदौ अस्माभिः ज्ञातव्यं, साङ्ख्यदर्शनस्य प्रमाणसङ्ख्या वर्तते 3। प्रत्यक्षम्, अनुमानं, शब्दः इति तत्र प्रमाणत्रयं वर्तते। परन्तु उपमानम् इति प्रमाणं साङ्ख्यदर्शने नास्ति। तर्हि एतस्य सम्यक् उत्तरं भविष्यति उपमानं। तदनु प्रश्नः अस्ति, साङ्ख्यदर्शनस्य सिद्धान्तः वर्तते। साङ्ख्यदर्शनस्य कः सिद्धान्तः वर्तते? साङ्ख्यदर्शने प्रमुखः सिद्धान्तः तत्र वर्तते विवर्तवाद, सत्कार्यवाद, असत्कार्यवाद, पिलूकपाकवाद। तर्हि साङ्ख्यदर्शनस्य सिद्धान्तः भवति असत्कार्यवाद, न क्षम्यताम्, अत्र सत्कार्यवादः वर्तते, न तु असत्कार्यवादः। तर्हि एतयोः मध्ये कदाचित् संशयः भविष्यति, असत्कार्यो वा सत्कार्यो वा। तर्हि तत्र सत्कार्यवादः एव वर्तते, न तु असत्कार्यवादः। तर्हि सत्कार्यवादस्य वयं तत्र कारिकां यदि पश्यामः, असत्करणात् उपादानग्रहणात् सर्वसम्भवभावात् सक्तस्य शक्यकरणात् कारणाभावात् च सत्कार्यं, साङ्ख्यकारिकायाः 9मे श्लोके एव तत्र उक्तं वर्तते। परन्तु आदौ असत्करणात् इति अस्ति, अतः कदाचित् असत्कार्यवादः इति मनसि आगच्छेत्। परन्तु अत्र प्रमाणं तत्र सिद्धान्तः अस्ति सत्कार्यवादसिद्धान्तः। तदनु प्रश्नः अस्ति, पञ्चतन्मात्रेषु न गण्यते। तर्हि तत्र यदि वयं सृष्टिक्रमं पश्यामः, तत्र
आदौ तत्र गुणाः यदा सम्भवन्ति सत्त्वरजतम, तदनन्तरं तमः गुणतः तत्र पञ्च तन्मात्राणि पुनः पञ्च तन्मात्रेभ्यः पञ्चमहाभूतानि भवन्ति, परन्तु तत्र पञ्चतन्मात्रेषु कस्य गणना न भवति इति प्रश्नः। तर्हि वयं जानीमः पञ्चतन्मात्राणि इन्द्रियविषयाः भवन्ति, शब्दस्पर्शरूपरसगन्ध, परन्तु तत्र पृथिव्याः गणना न भवति पञ्चतन्मात्रेषु। तर्हि पृथिवी कुत्र गण्यते? पञ्चमहाभूतेषु पृथिव्याः गणना भवति, पृथिवी अप् तेजो वायु आकाश इत्येषु। तदनन्तरं प्रश्नः अस्ति तल्लिङ्गं लिङ्गिपूर्वकं किं? लिङ्गलिङ्गिपूर्वकं ज्ञानं किं वर्तते? तर्हि प्रमाणसम्बन्धस्य प्रश्नः। तत्र त्रिविधं तत्र अनुमानम् आख्यातं तल्लिङ्गलिङ्गिपूर्वकम् इति तत्र उक्तं वर्तते साङ्ख्यमते। तर्हि तत्र त्रिविधम् अनुमानं वर्तते। तल्लिङ्गलिङ्गिपूर्वकं किम्? अनुमानं। तर्हि तस्य सम्यक् उत्तरं भवति अनुमानं, परन्तु तत् अनुमानं त्रिविधं भवति। एतत् लिखन्तु भवन्तः। अनुमानं कतिविधं साङ्ख्यदर्शने? त्रिविधं वर्तते। तर्हि त्रिविधं किं किं? पूर्ववत्, शेषवत्, सामान्यतो दृष्टम् इति। तत्र अनुमानं त्रिप्रकारकं भवति साङ्ख्यदर्शने। पूर्ववत् अनुमानं, शेषवत् अनुमानं, पुनः सामान्यतो दृष्टम् अनुमानं भवति। तदनन्तरम् अस्ति प्रकृतिविकृतयः कति इति। प्रकृतिविकृतयः कति वर्तन्ते? न प्रकृति न विकृति पुरुषः, परन्तु तादृशानि कानिचित् तत्त्वानि भवन्ति यानि प्रकृति अपि भवन्ति विकृतिषु अपि गण्यन्ते। तर्हि तादृशाः कति भवन्ति? तर्हि तत्र प्रकृतिविकृतयः 7 भवन्ति। 16 तु विकारः वर्तते, न तु प्रकृतिविकृति। तदनन्तरं निश्चयात्मिका वर्तते। प्रश्नः अस्ति निश्चयात्मिका वर्तते। एतद् वयं पूर्वमपि आलोचितवन्तः। तत्र निश्चयात्मिका भवति बुद्धिः। निश्चयात्मिका भवति बुद्धिः। बुद्धेः गुणाः कति? तत्र बुद्धेः कति गुणाः वर्तन्ते? पश्यतु, एतादृशः प्रश्नः तत्र साङ्ख्यकारिकायां प्रत्ययसर्गविभागस्यापि वर्तन्ते। तत्र बुद्धेः कति गुणाः इति प्रश्नः। तर्हि तत्र बुद्धेः 8 गुणाः वर्तन्ते। 8 गुणाः बुद्धेः। अध्यवसायो बुद्धिर्धर्मो ज्ञानं विराग ऐश्वर्यं सात्विकम् एतद्रूपं तामसम् अस्माद्विपर्यस्तम्। तर्हि तत्र बुद्धेः धर्म, ज्ञान, वैराग्य, ऐश्वर्य इति भेदेन 4 तत्र सात्विकगुणाः वर्तन्ते। तेषां विपरीतत्वेन यथा वयं वदामः अधर्म, अज्ञान, अवैराग्य, अनैश्वर्य इति तत्र तामसगुणाः सन्ति। तर्हि बुद्धेः गुणसङ्ख्या का इति प्रश्नः आगच्छति चेत् एतस्य सम्यक् उत्तरं भवति 8। अन्तःकरणेषु न गण्यते। अन्तःकरणेषु कस्य गणना न भवति? पश्यतु, तत्र करणसङ्ख्या कति इति प्रश्नः भवितुमर्हति। तत्र साङ्ख्यदर्शने कति करणानि सन्ति? तत्र यदि वयं पश्यामः करणं 13 करणानि तत्र सन्ति। तत्र साङ्ख्यदर्शने करणसङ्ख्या का? 13। परन्तु तेषु 13 करणेषु तत्र अन्तःकरणानि भवन्ति 3, बाह्यकरणानि भवन्ति 10। अन्तःकरणं त्रिविधं दशधा बाह्यं त्रयस्य विषयाख्यम् इति। तर्हि तानि अन्तःकरणानि कानि कानि? मनः, बुद्धिः, अहङ्कारः, 3 अन्तःकरणानि भवन्ति। अनन्तरम् एतानि 3 विहाय तत्र बाह्यकरणानि 10 करणानि वर्तन्ते। तर्हि अत्र अन्तःकरणेषु कस्य गणना न भवति? तर्हि पाणिः अत्र न गण्यते। तर्हि पाणिः कुत्र गण्यते? पाणिः बाह्यकरणेषु गण्यते। तत्र 5 कर्मेन्द्रियाणि यानि भवन्ति तानि सर्वाणि अपि कुत्र? बाह्यकरणेषु अन्तर्भवन्ति। तदनन्तरं प्रश्नः अस्ति साङ्ख्यदर्शनस्य सूक्ष्मशरीरे कति तत्त्वानि सन्ति? सूक्ष्मशरीरसङ्ख्या पश्यतु।
सम्पूर्णसाङ्ख्यदर्शने कति तत्त्वानि भवन्ति? 25। साङ्ख्यदर्शनस्य तत्त्वसङ्ख्या यदि पृच्छति तर्हि 25, परन्तु साङ्ख्यदर्शनस्य सूक्ष्मशरीरे कति तत्त्वानि भवन्ति इति प्रश्नः भवति तर्हि एतस्य सम्यक् उत्तरं भवति 18। तर्हि तत्र सूक्ष्मशरीरे कानि तत्त्वानि भवन्ति? तर्हि तत्र पञ्चज्ञानेन्द्रियाणि, कर्मेन्द्रियाणि, पुनः पञ्चतन्मात्राणि, मन, बुद्धि, अहङ्कार इत्यादीनि 18 तत्त्वानि तत्र अन्तर्भवन्ति। साङ्ख्ये असक्तयः कति? प्रत्ययसर्गस्य प्रश्नः। तर्हि तत्र प्रत्ययसर्गे विपर्यय, असक्ति, तुष्टि, सिद्धि इति भवति। तर्हि तत्र विपर्यय भवति 5, असक्ति भवति 28। तर्हि कति असक्तयः? 28 असक्तयः सन्ति। तुष्टिसङ्ख्या भवति 9, सिद्धिसङ्ख्या भवति 8। एतत् सर्वम् अन्तः पुस्तिकायां लिखन्तु। प्रमुखाः विषयाः मया उच्यन्ते। प्रत्ययसर्गस्य अपरं नाम किं वर्तते? प्रत्ययसर्गस्य नाम किम्? अपरं नाम किम्? तर्हि प्रत्ययसर्गस्य अपरं नाम वर्तते बुद्धिसर्गः। बुद्धिसर्गः इति वर्तते। तर्हि साक्षात् तत्र उक्तमेव अस्ति प्रत्ययसर्गविषये, तत्र बुद्धिसर्गः इति। तर्हि तत्र बुद्धिसर्गः एतस्य अपरं नाम अस्ति। अणिमादयः कति? तत्र सिद्धि इति अत्र कुत्रचित् तत्र अणिमादयः अपि गण्यन्ते, परन्तु तत्र अणिमादीनां संख्या का इति पृच्छति अत्र। तर्हि अणिमा, महिमा, गरिमा, लघिमा, प्राप्ति, प्राकाम्य, इषित्व, वशित्व इति भेदेन अणिमादयः 8 वर्तन्ते। तर्हि एतस्य सम्यक् उत्तरं भवति 8। पञ्चतन्मात्रेभ्यः केषाम् उत्पत्तिः भवति? पश्यतु, पञ्चतन्मात्राणि तत्र विकृत्य नाम विकृतिषु अपि भवन्ति, अन्तर्भवन्ति, परन्तु पञ्चतन्मात्राणि प्रकृति अपि भवन्ति। परन्तु केषां प्रकृति? तत्र पञ्चमहाभूतानां प्रकृतिः वर्तते। तर्हि तत्र पञ्चतन्मात्रेभ्यः केषाम् उत्पत्तिः भवति? पञ्चमहाभूतानां भवति। तर्हि पञ्चतन्मात्राणि तत्र प्रकृतित्वेन गण्यन्ते, पञ्चमहाभूतानि एतेषां विकृतयः भवन्ति। तर्हि अत्र पञ्चमहाभूतानाम् उत्पत्तिः केभ्यः भवति? पञ्चतन्मात्रेभ्यः। शब्दात्, तत्र शब्दस्पर्श रूप रस गन्ध इत्यस्ति। शब्दात् आकाशस्य उत्पत्तिः, स्पर्शात् वायुः उत्पद्यते, अनन्तरं रूपात् अग्निः, रसात् जलम्, अनन्तरं गन्धः अस्ति, गन्धतः पृथिव्याः उत्पत्तिः भवति। तदनु प्रश्नः अस्ति प्रतिविषयोऽध्यवसायो। पश्यतु, साक्षात् लक्षणस्य प्रश्नः अस्ति। प्रतिविषयोऽध्यवसायो दृष्टं, तत्र पङ्क्तितः प्रश्नः एषः। एतादृशः अपि प्रश्नः भवितुमर्हति। तर्हि तत्र प्रत्यक्षं यत् प्रमाणं भवति, दृष्टप्रमाणं वयं वदामः। तर्हि अत्र एवम् अस्ति, प्रतिविषयोऽध्यवसायो दृष्टं भवति। अर्थात् तत्र विषय पुनः इन्द्रिय अनयोः यदि साक्षात् संयोगः भवति तर्हि अत्र दृष्टम् इति अस्माभिः उच्यते। तदनु साङ्ख्यदर्शने कति तत्त्वानि सन्ति? एतत् वयं ज्ञातवन्तः, 25 तत्त्वानि। अनन्तरं साङ्ख्यकारिकायाः प्रणेता कः? पश्यतु, साङ्ख्यकारिकायाः प्रणेता अत्र विकल्पाः सन्ति। वाचस्पतिमिश्र, महर्षि कपिलाचार्य, आचार्य ईश्वरकृष्ण, महर्षि वेदव्यास। तर्हि ईश्वरकृष्णस्य कृतिः वर्तते साङ्ख्यकारिका। तर्हि आचार्यः ईश्वरकृष्णः एतस्य सम्यक् उत्तरं भवति। अत्र वाचस्पतिमिश्रः अस्ति, वदामि। तत्र वाचस्पतिमिश्रः अपि साङ्ख्यदर्शनस्य आचार्यः वर्तते। वाचस्पतिमिश्रः साङ्ख्यकारिकायाः एकं तत्र नाम भाष्यग्रन्थम् एकं लिखितवान्। तत्र महत्त्वपूर्णं यत् भाष्यम् अस्ति साङ्ख्यतत्त्वकौमुदी। एतत् लिखन्तु, साङ्ख्यतत्त्वकौमुदी। साङ्ख्यतत्त्वकौमुद्याः रचयिता वर्तते वाचस्पतिमिश्रः। साङ्ख्यकारिकायाः सर्वप्राचीनं भाष्यं यदस्ति तत् गौडपादस्य वर्तते। गौडपाद महोदयेन तत्र विरचितं वर्तते सर्वप्राचीनभाष्यं। परन्तु एतत् द्वितीयं महत्त्वपूर्णं भाष्यमस्ति साङ्ख्यतत्त्वकौमुदी इति। एतस्य रचयिता वर्तन्ते वाचस्पतिमिश्रमहोदयाः। तदनन्तरम् अत्र प्रश्नः अस्ति साङ्ख्यप्रवचनभाष्यस्य प्रणेता कः? पश्यतु,
एतदपि एकं भाष्यं वर्तते, साङ्ख्यप्रवचनभाष्यं। परन्तु साङ्ख्यप्रवचनभाष्यस्य रचयिता वर्तते प्रणेता विज्ञानभिक्षुः। एतस्य सम्यक् उत्तरं भवति विज्ञानभिक्षुः। तदनु प्रश्नः अस्ति, साङ्ख्यसूत्रे कति सूत्राणि वर्तन्ते? साङ्ख्यसूत्रस्य तत्र साङ्ख्यदर्शनेन सह सम्बन्धः वर्तते। साङ्ख्यसूत्रे कति सूत्राणि सन्ति? यथा योगसूत्रमस्ति तथैव साङ्ख्यसूत्रमपि वर्तते। परन्तु साङ्ख्यसूत्रस्य सूत्रसङ्ख्या का इति प्रश्नः भवति। तर्हि एतस्य सम्यक् उत्तरं भवति 37 537। पश्यतु, एतादृशाः विकल्पाः यदि भवन्ति तर्हि मनसि सन्देहः भवति, संशयः जायते। परन्तु एतस्य सम्यक् उत्तरम् अन्तिमः विकल्पः वर्तते 537। एवं प्रकारेण एते प्रमुखाः प्रश्नाः अत्र अस्माभिः आलोचिताः। विशेषरूपेण प्रणेतुः विषये, पुनः प्रमाणविषये, पुनः तत्र प्रकृतिविकृतिविषये, तदनु तत्र कस्मात् कस्य उत्पत्तिः भवति, सत्कार्यवादः, पुरुषबहुत्वम्, अत्र एकः विषयः अस्ति पुरुषबहुत्वं, पुनः त्रयाणां प्रमाणानां तत्र लक्षणम् अस्माभिः ज्ञातव्यं यदस्ति। तत्र शब्दस्य विषये मया तत्र प्रश्नः न निर्मितः। तत्र शब्दः नाम किम्? आप्तश्रुतिराप्तवचनं भवति, तत्र शब्दस्य लक्षणं। तदनन्तरं तत्र प्रकृतिस्वरूप कीदृशः वर्तते, प्रकृतेः तत्र गुणाः त्रयः तत्र गुणाः सन्ति, सत्त्व रज तमः इति। एवं प्रकारेण तत्र विविधाः विषयाः तत्र वर्तन्ते। सामान्यतया ये प्रश्नाः परीक्षायाम् आगमिष्यन्ति इति अहम् अचिन्तयं, तानेव प्रश्नान् अत्र भवतां पुरस्तात् मया तत्र ते एव प्रश्नाः आलोचिताः, तानेव प्रश्नान् अहं प्रस्तुतवान्। अतः अहं चिन्तयामि इमे प्रश्नाः भवतां कृते अवश्यम् उपयोगिनः स्युः। यदि भवन्तः इच्छन्ति तर्हि एतत् अन्येभ्यः अपि प्रेषयन्तु, येन सर्वेपि परीक्षार्थिनः उपकृताः भवेयुः। वयं पुनर्मिलामः। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः।